नमस्सर्वेभ्यः। रघुवंशस्य द्वादशस्य सर्गस्य अद्य द्वादशः पाठः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ 36 श्लोकात् आरभ्य 10 श्लोकान् पठामः। सम्रम्भं मैथिलीहासः क्षणसौम्यां निनायताम् निवातस्तिमितां वेलां चन्द्रोदय इवोदधेः। फलमस्योपहासस्य सद्यः प्राप्स्यसि पश्य माम् मृग्याः परिभवो व्याघ्र्याम् इत्यवेहि त्वया कृतम् इत्युक्त्वा मैथिलीं भर्तुः अङ्के निविशतीं भयात् रूपं शूर्पणखा नाम्नः सदृशं प्रत्यपद्यत। लक्ष्मणः प्रथमं श्रुत्वा कोकिला मञ्जुवादिनीं शिवाघोरस्वनां पश्चात् बुबुधे विकृतेति ताम् पर्णशालामथ क्षिप्रं विकृष्टासिः प्रविश्य सः वैरूप्यपौनरुक्त्येन भीषणां तामयोजयत्। सा वक्रनखधारिण्या वेणुकर्कशपर्वया अङ्कुशाकारयाङ्गुल्या तावतर्जयदम्बरे प्राप्य चाशुजनस्थानं खरादिभ्यस्तथाविधम् रामोपक्रममाचख्यौ रक्षः परिभवं नवम् मुखावयवलूनां तां नैरृतायत्पुरो दधुः रामाभियायिनां तेषां तदेवाभूदमङ्गलम् उदायुधानापततस्तान् दृप्तान् प्रेक्ष्य राघवः निदधे विजयाशंसां चापे सीतां च लक्ष्मणे एको दाशरथिः कामं यातु धाना सहस्रशः ते तु यावन्त एवाजौ तावांश्च ददृशे सतैः। शूर्पणखायाः कथाभागः अस्माभिः अधीयमानः अस्ति। पूर्वस्मिन् वर्गे यत्किमपि पठितं तद् संक्षेपेण दृष्ट्वा अग्रे गच्छामः। पञ्चवट्यां कामपीडिता रावणस्वसा इत्युक्ते शूर्पणखा आदौ रामस्य समीपे गच्छति। तदनन्तरं सीतायाः उपस्थितौ एव अहं त्वां पतिरूपेण स्वीकरोमि इति रामम् अवदत्। एतत् श्रुत्वा रामः शूर्पणखाम् उत्तरं दत्तवान्, हे कन्ये, अहं विवाहितः अस्मि, इत्युक्ते मम पत्नी अत्र एव अस्ति, त्वं मम अनुजस्य लक्ष्मणस्य सेवा कुरु इति। एतत् श्रुत्वा शूर्पणखा लक्ष्मणं प्रति गच्छति, परन्तु लक्ष्मणः अपि तां न स्वीकरोति। अतः पुनः सः रामं प्रति गच्छति। अनेन प्रकारेण सा गमनागमनं कुर्वत्याः नद्याः सदृशी अभवत्। शूर्पणखायाः एतां स्थितिं दृष्ट्वा सीता अहसत्। सीतायाः हसनेन शूर्पणखायाः मनसि क्रोधः जातः। इति पर्यन्तः कथाभागः अस्माभिः दृष्टः। इदानीम् अग्रे गच्छामः, परन्तु तस्मात् पूर्वम् एकः विषयः इदानीं मया वक्तव्यः अस्ति. So this is, I think, somewhat obvious, but I thought at some point in time I must explicitly mention this, that all these Mahakavyas, so it can be Shishupala-Vadha, it can be Raghuvamsha, Kiratarjuniyam, and so on, all these Mahakavyas are based on some kind of historic or Purana events. So for example, Raghuvamsha is a Kavya based on Raghu's dynasty. Shishupala-Vadha is based on one small component from Mahabharata, and so on. Now the point is that what the poets do is that they take this particular theme and then they add a lot of imagination to it, they add their creativity to it, and as a result this kavya is produced. In other words, in this kavya, it can be Raghuvamsha, it can be Shishupala-Vadham, Kiratarjuniyam, anything except for the primary events. Nothing can be certified or can be attested as in accordance with the real reference. So basically the primary events are kept as it is. However, the characters might be portrayed in a completely different manner. So these kavyas should be purely considered as a literary piece of work.
they cannot be taken as a proof or as an attestation of what actually happened. So we should always remember this while studying all these Mahakavyas. This was a small point that I wanted to discuss. Now we will move on to this particular story. रघुवंशस्य 12 सर्गस्य 37 अयं श्लोकः। फलमस्योपहासस्य सद्यः प्राप्स्यसि पश्य मां मृग्याः परिभवो व्याघ्र्याम् इत्यवेहि त्वया कृतम्। बहु सरलः श्लोकः। अयं सम्पूर्णः श्लोकः शूर्पणखायाः वाक्यम् अस्ति। इत्युक्ते सीतायाः हसनं दृष्ट्वा क्रुद्धा जाता शूर्पणखा सीतां प्रति किं वदति एतत् सर्वम् अस्मिन् श्लोके दत्तमस्ति। फलम् अस्य उपहासस्य सद्यः प्राप्स्यसि पश्य मां मृग्याः परिभवः व्याघ्र्याम् इति अवेहि त्वया कृतम्। Now because this is just a statement spoken by Shurpanakha, अत्र भिन्न प्रकारेण अन्वयं कुर्मः। क्रुद्धा शूर्पणखा सीताम् उद्दिश्य अत्र वदति। अत्र त्रीणि वाक्यानि अस्मिन् श्लोके सन्ति, अतः प्रत्येकं वाक्यं पृथक् रूपेण स्थापयामि। अस्य उपहासस्य फलं सद्यः प्राप्स्यसि, मां पश्य, त्वया कृतं मृग्याः व्याघ्र्यां परिभवः इति अवेहि इति त्रीणि वाक्यानि तत्र शूर्पणखा सीताम् उद्दिश्य वदति। पश्यामः क्रमेण। प्रथमं वाक्यम् अस्य उपहासस्य फलं सद्यः प्राप्स्यसि। एवरीथिंग इज इन द फर्स्ट लाइन। अस्य उपहासस्य फलं सद्यः प्राप्स्यसि। अस्य उपहासस्य इत्युक्ते इदानीं त्वया यत् किमपि हासः कृतः, यू मेड फन ऑफ मी, यू मॉक्ड मी, एतस्य परिहासस्य, उपहास इत्युक्ते परिहासः, उपहस्यते इति उपहासः घय प्रत्ययान्तः शब्दः अस्ति। फलम् इत्युक्ते रिजल्ट, परिणामः। सद्यः इत्युक्ते इमीडिएटली, राइट अवे, अचिरात्। प्राप्स्यसि इत्युक्ते लप्स्यसे। अतः यत्किमपि हसनं त्वया कृतं तस्य फलम् इमीडिएटली त्वं द्रष्टुं शक्नोषि। मां पश्य, जस्ट लुक एट मी, व्हाट आई विल डू नाउ। त्वं माम् अवलोकय, अहं यद् वदामि तद् ध्यानं दत्वा शृणु इति द्वितीयं वाक्यं। तृतीयं वाक्यं त्वया कृतम् इत्युक्ते त्वया यत्किमपि कार्यं कृतं, वॉट एवर वाज योर बिहेवियर, तत्कृतं मृग्याः व्याघ्र्यां परिभवः इति अस्ति इति अवेहि। त्वया यः मम परिहासः कृतः सः मृग्याः व्याघ्र्यां परिभवः। परिभव इज डिसरिस्पेक्ट। संस्कृते अनादरः, नॉट इंग्लिश अनादर, संस्कृते अनादरः आदरस्य विरुद्धः। सो अ डियर, मृगी, as if she is making a disrespect to a tigress, Vyagri. Mrugyaha Vyagryam Paribhavaha. Harinya Kruta Vyagriyaha Anadaraha. Mrugi ityukte Harini, Harinasya Stri. Vyagri ityukte Vyagrasya Stri. परिभवः इत्युक्ते अनादरः, अवमानः, अवहेलनम्। अतः त्वया यत्किमपि कृतं तत् मृगी व्याघ्र्याः अनादरं कुर्वती अस्ति इति एव त्वं जानीहि। अत्र व्याघ्र्यां परिभवः इत्यत्र विषय सप्तमी अस्ति। विषय सप्तमी, आई थिंक वी डिस्कस दिस इन वन ऑफ द प्रीवियस क्लासेस एज वेल। गुरौ विश्वासः, ईश्वरे भक्तिः, तथैव व्याघ्र्यां परिभवः, व्याघ्र्याः विषये परिभवः इति अत्र आशयः। तत्रैव मृग्याः इति षष्ठी भवति। रामस्य गुरौ विश्वासः, तथैव मृग्याः व्याघ्र्यां परिभवः। एंड द लास्ट वर्ड अवेहि, अव उपसर्ग पूर्वकः इण इति धातोः लोट लकारस्य मध्यम पुरुष एकवचनम् अस्ति। जानीहि, अवगच्छ, अंडरस्टैंड इति आशयः। अनेन प्रकारेण बहु सरलः श्लोकः किमपि नास्ति। शूर्पणखायाः वाक्यत्रयम् अत्र दत्तमस्ति। अस्य उपहासस्य फलं सद्यः प्राप्स्यसि, मां पश्य, त्वया कृतं
मृग्याः व्याघ्र्यां परिभवः इति अवेहि। अर्थः सीतायाः हासं श्रुत्वा क्रुद्धा जाता शूर्पणखा ताम् अवदत्, अस्य परिहासस्य परिणामं त्वम् अद्य एव लप्स्यसे। अहं किं वदन्ती अस्मि तत् शृणु। त्वया यः परिहासः कृतः सः हरिण्या व्याघ्र्याः कृतः अवमानः एव अस्ति इति मन्यस्व। पुस्तके तु अस्य श्लोकस्य अर्थः एव न दीयते। किमर्थमिति चेत् इट्स् ओन्ली अ डायलॉग, इट्स् ओन्ली अ स्टेटमेंट. So I think they have combined this shloka with the next shloka. But even in the next shloka, they don't give the artha of this. They just said Shurpanakha was angry and she abused Sita. Kim sa uktavati iti atra asmin shloke dattam asti. रघुवंशस्य 12 सर्गस्य 38 श्लोकः। इत्युक्त्वा मैथिलीं भर्तुः अंके निविशतीं भयात्, रूपं शूर्पणखा नाम्नः सदृशं प्रत्यपद्यत। इदानीम् इत्युक्त्वा, इत्युक्ते पूर्वस्मिन् श्लोके शूर्पणखायाः यानि वाक्यानि अस्माभिः दृष्टानि तानि उक्त्वा इदानीं शूर्पणखा स्वस्य रूपं, घोराम् आकृतिं प्रकटीकरोति। इत्युक्त्वा मैथिलीं भर्तुः अंके निविशतीं भयात्, रूपं शूर्पणखा नाम्नः सदृशं प्रत्यपद्यत। पुनः सरलः श्लोकः। किमत्र क्रियापदं? प्रत्यपद्यत, अबोधयत्, अदर्शयत् इति अर्थः। प्रति उपसर्गपूर्वकः पद इति आत्मनेपदी धातुः, पद्यते इति लट् लकारे, अपद्यत इति लङ् लकारे, प्रति प्लस अपद्यत, प्रत्यपद्यत, अदर्शयत्, अबोधयत् इति आशयः। का प्रत्यपद्यत? शूर्पणखा, रावणस्य स्वसा, रावणस्य भगिनी शूर्पणखा. This is the first time the word Shurpanakha comes in the story. So let me give the derivation. Shurpani iva nakhaha or Shurpaha iva nakhaha. I have seen both the forms. Shurpani iva nakhaha asyaha sa Shurpanakha. Shurpa ityukte winnowing basket. Prasfotanam. Nakha ityukte kararuhaha. शूर्पः यथा दृश्यते तथैव यस्याः नखाः सन्ति सा शूर्पणखा। एतादृशी शूर्पणखा किम् अदर्शयत्, किम् प्रत्यपद्यत? स्वस्य नाम्नः सदृशं रूपम्. So her name says Shurpani iva nakhaha. Exactly like that, she showed her rupa with the nails looking like the winnowing basket. सदृशम इत्युक्ते समानं तुल्यं, समानः एव दृश्यते इति सदृशं। स्वस्य नाम्नः सदृशां घोराकृतिं स्व्यकरोत्. In the immediately next shloka, you can actually see the detailed description of her nails and her fingers and so on. So तादृशीं घोराकृतिं सा स्व्यकरोत्, सा स्वकीयं राक्षसरूपम् अदर्शयत् इति आशयः। किं कृत्वा, कदा सा स्वस्य रूपम् अदर्शयत्? प्रथमः शब्दः इत्युक्त्वा। सीतायाः हासं श्रुत्वा क्रुद्धा जाता शूर्पणखा। पूर्वस्मिन् श्लोके यथा अस्माभिः दृष्टम्, अस्य उपहासस्य फलं सद्यः प्राप्स्यसि, मां पश्य, त्वया कृतं मृग्याः व्याघ्र्यां परिभवः इति अवेहि इति सर्वम् उक्त्वा शूर्पणखा स्वस्य मूलरूपम् अदर्शयत्। काम् उक्त्वा, नो चेत् काम् अदर्शयत्? मैथिलीं, सीतां। मैथिलीं इति शब्दः अत्र अस्ति. We have already seen the derivation of this word. कीदृशी मैथिली? भर्तुः अंके भयात् निविशति. The remaining part of the first line. Now when Shurpanakha started shouting, Sita got afraid and she went closer to Rama. She sat on lap of Rama, and that is what is being described over here. Bhartuhu anke bhayat nivishati. Bhartuhu ityukte patyuhu, anka lap katipradeshaha, bhayah ityukte bhitihi,
निविशति इत्युक्ते प्रवेशं कुर्वती, आलिङ्गनं ददति। शूर्पणखायाः वक्तव्येन भयं प्राप्य स्वस्य पत्युः इत्युक्ते रामस्य अङ्के प्रवेशं कुर्वतीं सीतां शूर्पणखा स्वस्य नाम्नः सदृशं रूपम् अदर्शयत् इति आशयः। Once again, very simple shloka. कः अन्वयः? भयात् भर्तुः अङ्के निविशतीं मैथिलीं। तदनन्तरं पूर्वस्मिन् श्लोके यत्किमपि उक्तं तत्सर्वम् अत्र स्थापनीयं, डॉट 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 मां पश्य डॉट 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 इति सर्वम् उक्त्वा शूर्पणखा नाम्नः सदृशं रूपं प्रत्यपद्यत। अर्थः भीत्या पत्युः अङ्के प्रवेशं कुर्वतीं सीतां मां पश्य इत्यादिकं सर्वम् उक्त्वा शूर्पणखा स्वकीयं घोरराक्षसरूपम् अदर्शयत्। पुस्तके दत्तः अर्थः सीतया अपहासे कृते शूर्पणखा अतीव क्षुब्धा सती रोषेण तां भर्तुः अङ्के निलीनां भर्त्सयन्ती स्वनामोचितम् आकारं शूर्पाकारनखयुक्तं दर्शितवती. So as I said in the previous shloka, whatever was the message in the previous shloka, the entire thing has been captured in the artha in your book just with one word, bhartsayanti. All that bhartsana which was given in the previous shloka is not captured over here. रघुवंशस्य 12 सर्गस्य 29 श्लोकः। लक्ष्मणः प्रथमं श्रुत्वा कोकिला मञ्जुवादिनीं शिवाघोरस्वनां पश्चाद् बुबुधे विकृतेति ताम्। लक्ष्मणस्य चिन्तनम् अत्र कालिदासेन वर्णितमस्ति। लक्ष्मणः प्रथमं श्रुत्वा कोकिलां मञ्जुवादिनीं शिवा अघोरस्वनां पश्चाद् बुबुधे विकृता इति ताम्। क्रियापदं बुबुधे। बुध इति धातोः लिट् लकारस्य प्रथमपुरुषैकवचनं बुध अवगमने, अवगच्छति, जानाति इति आशयः। बुबुधे इत्युक्ते अबुध्यत, अजानात्, ज्ञातवान् इति अर्थः। कः ज्ञातवान्, कः बुबुधे? लक्ष्मणः, रामस्य अनुजः लक्ष्मणः इदानीं किञ्चित् ज्ञातवान्। कथं बुबुधे? श्रुत्वा। श्रुत्वा इत्युक्ते आकर्ण्य। किम् आकर्ण्य? शूर्पणखायाः वचनम् आकर्ण्य। Whatever Shurpanakha said to Sita, Lakshmana heard it and then he understood something. Lakshmanaha kam bubudhe tam ityukte Shurpanakham bubudhe. He understood the real nature of Shurpanakha. Kim bubudhe? Vikrutam. शूर्पणखा सुंदरी स्त्री नास्ति, अपितु विकृता अस्ति, मायाविनी अस्ति इति लक्ष्मणः अवागच्छत्। शूर्पणखायाः स्वरं श्रुत्वा तस्याः रूपं परिवर्तितं च दृष्ट्वा एषा मायाविनी अस्ति इति लक्ष्मणः अवगतवान्। इदानीं ताम् इत्युक्ते काम इति शूर्पणखायाः विशेषणद्वयस्य आधारेण वर्णनं कृतमस्ति। कीदृशीं ताम्? प्रथमं कोकिलामञ्जुवादिनीं, पश्चात् शिवाघोरस्वनां. Very beautiful words. First she was very sweet and talking very lively, and as soon as Sita laughed at her, or as soon as Rama and Lakshmana both rejected her, she became extremely furious and showed her original form. Therefore she must be Mayavini, is what Lakshmana understood. So here Kalidasa describes both the states, how the Shurpanakha was before and how the Shurpanakha was after, with two very beautiful Visheshanas. Prathamam Kokilamanjuvadinim, Paschat Shiva Ghoraswanam. There is a L present over here by typing mistake. L should not be there. Prathamam Kokila Manjuvadinim, Paschat Shiva Ghoraswanam. Prathamam ityukte adau prarambhe, कोकिला मंजुवादिनी इत्युक्ते
कोकिला इव मञ्जुवादिनी उपमान पूर्वपद कर्मधारय यथा कोकिला मञ्जुलस्वरेण वदति तथैव स्वरः यस्याः अस्ति सा कोकिला मञ्जुवादिनी। कोकिला इत्युक्ते पिकः पक्षिविशेषः, the bird cuckoo which is famous for singing, so has a very beautiful voice. मञ्जुवादिन् इत्युक्ते मञ्जु वदति इति शीलम् अस्य। मञ्जु इत्यस्य अर्थः मनोरमं, सुन्दरं, शोभनं। शोभनं वदति, केवलं वदति इति न, एकवारं वदति चेत् मञ्जुवादिन् इति न, शोभनं वदति इति शीलम् अस्य। somebody who always talks sweet, सः मञ्जुवादिन्। नकारान्तः शब्दः, स्त्रीलिङ्गे नीप् प्रत्यये कृते मञ्जुवादिनी इत्युक्ते प्रारम्भे यदा रामं प्रति गत्वा त्वं मया सह विवाहं कुरु इति सा अपृच्छत्, तस्मिन् समये सा बहु शोभनं वदन्ती आसीत्, अतः सा मञ्जुवादिनी आसीत् इति लक्ष्मणस्य मतं जातम्। आदौ रामेण लक्ष्मणेन वा सह विवाहं कर्तुम् इच्छति शूर्पणखा बहु मधुरम् अभाषत इति आशयः। अनन्तरं किम् अभवत्? अन्यदपि विशेषणं तत्र अस्ति, पश्चात् शिवाघोरस्वनाम्। पश्चात् इत्युक्ते अनन्तरं रामलक्ष्मणाभ्यां निराकरणात् तथा च सीतायाः हासात् अनन्तरं सा कीदृशी अभवत्? शिवाघोरस्वनाम्। शिवा, a female fox, how that would shout or how that would make noise, Shurpanakha had same kind of voice or same kind of pitch when she was shouting at Sita. So Shrugali Sadrushaha Vikrutaha Swaraha Yasyaha Asti Tam ityukte Shiva Ghoraswanam. Shiva ityukte Shrugali, Ghoraswana ityukte Ghoraha Tivraha Shabdaha Yasyaha Sa. Ghora is तीव्र, विकृत, उच्च, भयावहः। स्वन इत्यस्य अर्थः शब्दः, अतः घोरस्वना इत्युक्ते घोरः शब्दः यस्याः सा कीदृशं? शिवायाः इत्युक्ते शृगाल्याः स्वरसदृशः। अतः शिवायाः घोरस्वनः इव घोरस्वनः यस्याः सा। This is उपमान पूर्वपद बहुव्रीहि, like गजस्य आननम् इव आननं यस्य. So शिवायाः घोरस्वनः इव घोरस्वनः यस्याः सा इति शिवा घोरस्वना इत्युक्ते अनन्तरं शूर्पणखायाः स्वरः शृगाली सदृशः, बहु तीव्रः, भयानकः, विकृतः आसीत् इति सर्वं लक्ष्मणः अवगतवान्। अतः अन्वयः, लक्ष्मणः प्रथमं कोकिलामञ्जुवादिनीं पश्चात् शिवाघोरस्वनां तां श्रुत्वा विकृता इति बुबुधे। आदौ रामलक्ष्मणाभ्यां सह विवाहं कर्तुम् इच्छति शूर्पणखा मञ्जुलस्वरेण, I think this is ह्रस्व, मञ्जुलस्वरेण वदति स्म, परन्तु ताभ्यां निराकरणात् अनन्तरं सा शृगाली इव घोरस्वरेण वक्तुं प्रारभत। ताम् एतादृशीं दृष्ट्वा इयं मायाविनी अस्ति इति लक्ष्मणः अवागच्छत्। पुस्तके दत्तः अर्थः, प्रथमं कोकिलस्वरां पश्चात् भैरवस्वनां. So swara and swana, swara is pitch, swana is shabd. प्रथमं कोकिलस्वरां पश्चात् भैरवस्वनां तां शूर्पणखां लक्ष्मणः मायाविनीम् अवगतवान् इति आशयः। रघुवंशस्य 12 सर्गस्य 40तमः श्लोकः। पर्णशालामथ क्षिप्रं विकृष्टासिः प्रविश्य सः वैरूप्यपौनरुक्त्येन भीषणां तामयोजयत्। इदानीं लक्ष्मणेन शूर्पणखायाः नासिका कर्णं द्वे अपि छिन्ने इति अत्र आशयः।
पर्णशालाम् अथ क्षिप्रं विकृष्ट असिः प्रविश्य सः वैरूप्यपौनरुक्त्येन भीषणां ताम् अयोजयत्. So the storyline says the nose and the ear was cut, but you don't see that particular exact reference in this shloka. Kalidasa puts the same meaning in a very beautiful style. Let's see how he puts it. क्रियापदम् अयोजयत् द्वितीयायाः पङ्क्तेः अन्ते अस्ति. अयोजयत् इत्युक्ते नियोजितवान्. नियोजितवान् अस्य श्लोकस्य सन्दर्भेण विशिष्टां स्थितिं कृतवान्, made something or sent to a particular certain state इति अर्थः. अयोजयत् युज इति धातोः णिजन्तस्य लङ्लकारस्य प्रथमपुरुषैकवचनं. कः अयोजयत्? सः इत्युक्ते लक्ष्मणः अयोजयत्. लक्ष्मणस्य विशेषणं प्रथमायां विद्यमानः शब्दः विकृष्टासिः. कीदृशः लक्ष्मणः? विकृष्टासिः लक्ष्मणः. विकृष्टः असिः येन सः. विकृष्टः इत्युक्ते कोशात् निष्कासितः. असिः इत्युक्ते खड्गम्. So he had taken out his sword from its cover. कोशात् असिः, कोशात् खड्गं तेन निष्कासितम् आसीत्, विस्तारितम् आसीत्, उद्यतम् आसीत्. तादृशः विकृष्टासिः लक्ष्मणः. सः लक्ष्मणः येन शस्त्रं बहिः निष्कासितम् आसीत्, सः न्ययोजयत्. किं कृत्वा? पर्णशालां क्षिप्रं प्रविश्य. There is also a word atha over there, but that's just to continue the context and to use as a filler for the chanda purti. So Lakshmanaha kim krutva nyayojayat parnashalam kshipram pravishya. Parnashala, parnanirmita shala, just like parnakuti is parnanirmita kuti. So this is uttara padalopi. Some people also call madhyama padalopi karmadharaya. Vane nirmita kuti. So she, Shurpanakha, was inside that particular parnashala. He entered in that parnashala and he cut her nose and ear. That will come ahead. So parnashalam kshipram. Kshipram ityukte avilambena, immediately, without any delay of time. So shighram, tvaritam, drutam, satwaram. क्षिप्र इति अकारान्त नपुंसकलिंग शब्दः अत्र क्रियाविशेषण रूपेण प्रयुज्यते. क्षिप्रं प्रविश्य. अतः अत्र क्रियाविशेषणानां नित्यं नपुंसकलिंगं द्वितीया एकवचनम् अस्ति. क्रियाविशेषणास् should always be used in नपुंसकलिंग द्वितीया एकवचन. अतः अत्रापि नपुंसकलिंगे द्वितीया एकवचने क्षिप्रम् इति शब्दः अस्ति. प्रविश्य, प्रवेशनं कृत्वा, प्रवेशं कृत्वा इति आशयः. ताम नियोजयत्, ताम भीषणाम. ताम इत्युक्ते शूर्पणखां. भीषणा, भीषयते सा भीषणा, the one who frightens others. भीतिं जनयति, भयावहा, भयंकरा, घोराकृतिः. एतादृशी भीषणा शूर्पणखा ताम लक्ष्मणः न्ययोजयत् इत्युक्ते तस्याः विशिष्टां स्थितिं कृतवान्. So far so good. And next is the brilliance of Kalidasa. He does not say the Nasika and the Karna was cut. What does he say? He says that Shurpanakha was already Virupa. All that Lakshmana did is he doubled her Vikruti. Lakshmanaha Shurpanakham katham nyayojayat vairupya paunaruktyena. वैरूप्यम इत्युक्ते विरूपस्य भावः, कुरूपता. पौनरुक्त्य इत्युक्ते पुनरुक्तेः भावः, रिपीटिशन. पुनः उक्तिः, पुनः तादृशीः एव कृतिः इति आशयः. वैरूप्यस्य पौनरुक्त्यम. She already was virupa. He repeated that property in her. So Shurpanakha virupa asit. तस्याः वैरूप्यं लक्ष्मणः वर्धितवान् इत्युक्ते द्विगुणीकृतवान्. लक्ष्मणः शूर्पणखायाः नासिकां कर्णं च छित्त्वा तस्याः विकृत्यां वर्धनं कृतवान्.
तां विरूपतां प्रति पुनः प्रेषितवान् इति अर्थः। अन्वयः अथ सः विकृष्टासिः पर्णशालां क्षिप्रं प्रविश्य तां भीषणां वैरूप्यपौनरुक्त्येन अयोजयत्. The idea to come with a concept like Vairupya Paunaruktyena is what Kalidasa's Pratibha is. अर्थः लक्ष्मणः खड्गं कोशात् निष्कास्य पर्णकुटीं प्रविश्य भयंकरायाः शूर्पणखायाः नासिकां कर्णं च छित्त्वा तस्याः विरूपतां, there is a typing mistake, it should be दीर्घ, विरूपतां बहु अवर्धयत. पुस्तके दत्तः अर्थः लक्ष्मणः सत्वरं कोशात् खड्गम् आकृष्य पर्णशालां प्रविश्य स्वतः विकृताकारां, so originally she was विकृताकारा, तां राक्षसीं कर्णनासादिच्छेदेन विकृताम् अकरोत् इति आशयः. रघुवंशस्य 12 सर्गस्य 41तमः श्लोकः. सावक्रनखधारिण्या वेणुकर्कशपर्वया अंकुशाकारया अंगुल्या तावतर्जयदंबरे. इदानीं स्वस्याः नासिका कर्णं च छिन्नं जातम् इति दृष्ट्वा भयभीता परन्तु क्रुद्धा एतादृशी शूर्पणखा तान् इत्युक्ते रामलक्ष्मणसीताः एतान् सर्वान् भीतिं दर्शयित्वा स्वस्थानं प्रति जगाम इति अस्य श्लोकस्य आशयः अस्ति. It is in this shloka which I mentioned her anguli, her nakha have been very beautifully described by Kalidasa. Let's see. Sa vakra nakhadharinya venukarkasha parvaya ankush akaraya angulya, typing mistake, tau atarjayat, tavatarjayat, that's a sandhi, tau atarjayat ambare. पश्यामः किं क्रियापदम् अतर्जयत्. अतर्जयत् इत्युक्ते अभर्त्सयत्, abused, frightened, threatened, scolded, अभाययत्. इदानीं शूर्पणखा एकस्मिन् स्थले भीता अस्ति, अपरस्मिन् स्थले क्रुद्धा अपि अस्ति, अतः सा तान् अभर्त्सयत्. का सा इत्युक्ते शूर्पणखा. कम् अतर्जयत्? तौ इत्युक्ते रामलक्ष्मणौ. तौ अतर्जयदंबरे. Sita was already frightened completely. Therefore, now she is frightening Rama and Lakshmana. Therefore, dvivachanam. Tau atarjayat. This is dvitiya dvivachanam. Karma padamasti. Tau ityukte Rama Lakshmanau. Kutra atarjayat. Now she was in this Parnashala. As soon as Lakshmana cut her nose and ear, she immediately flew in the sky. Ataha ambare. Now she is on her way back to Janasthana. अतः अंबरे. अंबर इति अकारान्ते नपुंसकलिङ्गशब्दः. गगनम् आकाशः इति आशयः. आकाशे सति सा तौ अतर्जयत्. केन अतर्जयत्? कस्य साहाय्येन सा भीतिं दर्शितवती? अंगुल्या. अंगुली इत्युक्ते कर्णिका, करशाखा, शरीरावयविशेषः, फिंगर्स. अंगुलीनाम् आधारेण सा रामं लक्ष्मणं च अभाययत् इति अस्य श्लोकस्य सामान्यः अर्थः. सा तौ अंगुल्या अंबरे अतर्जयत्. And now the three remaining words, Vakranakadharini, Venukarkasha Parva and Ankushakara. These three are the Visheshanas of Anguli. Kidrishi Anguli, Vakranakadharini Anguli. Punah Kidrishi Anguli, Venukarkasha Parva Anguli. Punah Kidrishi Anguli, Ankushakara Anguli. All feminine. सर्वाणि शूर्पणखायाः न अपितु अंगुल्याः विशेषणानि सन्ति. क्रमेण पश्यामः. कीदृशा अंगुल्या सा अतर्जयत्? वक्रनखधारिण्या. वक्रनखधारिन्.
इत्युक्ते वक्रनखान् धरति इति शीलम् अस्य। वक्रनखधारिन् इति पुल्लिङ्गे अस्ति, नकारान्तशब्दः, तत्र स्त्रीलिङ्गे नीप् प्रत्यये कृते वक्रनखधारिणी। वक्र इत्युक्ते तिर्यक् कुटिलं, नख कररुह, वक्राः नखाः विशेषणपूर्वपद, द कर्व्ड नेल्स, वक्राः नखाः इति वक्रनखाः, वक्रनखान् धरति इति शीलम् अस्याः, सा वक्रनखधारिणी। You can say vakaranakhan dharati, but technically, grammatically, it's not a lat lakara where she is holding the vakaranakhas at that moment. It's basically, it's her habit. So she has been doing it for quite some time. Vakranakhan dharati iti sheelam asya, sa vakranakha dharini shurpanakha iti no. I mean, eventually it will be shurpanakha. Parantu idanim asmin shloke vakranakha dharini anguli. Why not Shurpanakha? Why Anguli? Because if you try to map Vakranakha Dharini with Shurpanakha, the vibhaktis don't match. Sa Shurpanakha iti prathamayam asti. If a word is Visheshana of Shurpanakha, it should again be in Prathama. So Vakranakha Dharini Shurpanakha iti vaktum shakyate. Parantu tadrisham nasti. Vakranakha Dharinya iti tritiyayam asti. So you have to find a word in the tritiya which is Angulya. Ataha tatra Visheshana Vishesha bhavaha asti. यासु अंगुलीषु वक्राः नखाः आसन् तादृग्भिः अंगुलीभिः शूर्पणखा रामलक्ष्मणौ अभाययत् इति अर्थः. That is one विशेषण, वक्रनखधारिणी अंगुली. द्वितीयं विशेषणं वेणुकर्कशपर्वा. पुनः कीदृश्या अंगुल्या अतर्जयत्? वेणुकर्कशपर्वया. वेणुकर्कशानि पर्वाणि यस्याः सा. Let me explain this. Venu means bamboo, vamshah. Karkashah ityukte kathorah, kathinah, ghanah. And parvan ityukte granthi, the joints between the small parts of finger. So the joints, the knots in that particular finger, they were as hard as a bamboo. Venuhu iva karkashaha iti venu karkashaha, venu karkashani parvani yasyaha. All the fingers are being described as those whose joints were as hard as bamboo. Pullinge venu karkasha parvan iti nakaranta shabdah asti. स्त्रीलिंगे वेणुकर्कश पर्वा इति आकारान्तः शब्दः अस्ति. सा अंगुली यस्याः पर्वाणि इत्युक्ते यस्याः जॉइंट्स वेणुसदृशानि कठिनानि आसन् ताभिः अंगुलीभिः शूर्पणखा रामलक्ष्मणौ अभाययत्. So that's the second visheshana. The first was Vakranakadharini Anguli. The second is Venu Karkasha Parva Anguli. And the third is Ankushakara Anguli. Punah Kidrisha Angulya Atarjayat Ankushakaraya. Ankusha ityukte srunihi, a pointed hook typically used to control an elephant. गजस्य नियंत्रणार्थं प्रयुक्तं शस्त्रम् अंकुशः इति उच्यते. तस्य आकारः यथा अस्ति तथैव तस्याः अंगुल्याः आकारः आसीत्. See how powerful words can be used if you have that kind of pratibha. By looking at these three words, the exact picture gets painted in front of our eyes. Ankushakarah, ankushasya akarah iva akarah yasya इत्युक्ते सा अंगुली यस्याः आकारः अंकुशस्य आकारस्य सदृशः आसीत् एतादृश्या अंगुल्या शूर्पणखा. और you can have बहुवचनम एतादृशीभिः अंगुलीभिः. I mean the shloka uses ekavachan probably for chanda, but it doesn't make sense to say with one finger she frightened them. So etadrushibhihi angulibhihi शूर्पणखा रामलक्ष्मणौ अभाययत् इति आशयः.
अन्वयं पश्यामः। सा वक्रनखधारिण्या वेणुकर्कशपर्वया अंकुशाकारया च अंगुल्या तौ अंबरे अतर्जयत्। शूर्पणखायाः अंगुल्यः सृणिसदृशाः आसन्, that is अंकुशाकारा। तासां नखानि वक्राणि, that is वक्रनखधारिणी। तथा च ग्रंथयः कठिनाः आसन्, that is वेणुकर्कशपर्वा। तादृग्भिः अंगुलीभिः सा रामलक्ष्मणौ अभाययत्। पुस्तके दत्तः अर्थः। विरूपिता शूर्पणखा उत्पत्य गगने स्थिता सती तौ रामलक्ष्मणौ वक्रनखया वेणुवत्कर्कशपर्वया अत एव अंकुशाकारया अंगुल्या तर्जितवती। She frightened them and she went back to Janasthana where Khara and Dushana are present. So that leads us to the next story.